भारवी विरचितस्य किरातार्जुनीय महाकाव्यस्य यः प्रथमः सर्गः वर्तते तस्य प्रथमः श्लोकः श्रियः कुरूणामधिपस्य पालनीम् इत्यादि वर्तते। अस्य श्लोकस्य उत्तरार्धः यः वर्तते स भवद्भिः पठितः। विदितः ज्ञानवान् वर्णिलिंगी ब्रह्मचारी वेशधारी सः वनेचरः द्वैतवने युधिष्ठिरं समाययौ इति ज्ञातम्। सः वर्णिलिंगी सः कः वर्तते तर्हि उच्यते पूर्वार्धे अस्य पद्यस्य पूर्वार्धः अस्ति श्रियः कुरूणामधिपस्य पालनीं प्रजा सुवृत्तिं यमयुंक्त वेदितुम्। तो यम अयुंक्त यम वनेचरम अयुंक्त नियुक्तवान् अयुंक्त इति युजिर योगे इति धातुः वर्तते। रुधादिगणे अयं धातुः पठितः अस्ति। तस्य धातोः आत्मनेपदे रूपं वर्तते अयुंक्त। आत्मनेपदे लट्लकारस्य प्रथम पुरुषस्य एकवचनं वर्तते। युजिर योगे धातोः लङ्लकारस्य प्रथम पुरुषस्य एकवचनम् अस्ति, न तु लट्लकारे लङ्लकारे अस्ति। तो यम वनेचरम अयुंक्त नियुक्तवान् स वनेचरः युधिष्ठिरं समाययौ। तो कः नियुक्तवान् प्रसंगतः ज्ञायते युधिष्ठिरः एव। युधिष्ठिरः एव यम वनेचरं नियुक्तवान् स वनेचरः आगतः। किमर्थं नियुक्तवान् तर्हि अस्ति वेदितुं। विद ज्ञाने धातुः अस्ति। वेत्ति वित्तः विदन्ति इति रूपं भवति। तुमुन् प्रत्ययः वर्तते तर्हि वेदितुं ज्ञातुम् इति अर्थः। विद धातुः तुमुन् प्रत्ययः अर्धातुकस्य इट् बलादे इति इट् आगमः भवति। पुनः पुङन्त लघुपधस्य च इति सूत्रेण इकारस्य स्थाने गुणः एकारः। तो वेदितुं ज्ञातुं यम नियुक्तवान्। तर्हि किं ज्ञातुं तो वृत्तिं ज्ञातुं। वृतु वर्तने धातुः अस्ति वर्तते इति रूपं भवति। तस्मात् तिन् प्रत्ययः वर्तते तर्हि वृत्तिं वृत्ति शब्दः स्त्रीलिंगः अस्ति। तो वृत्तिं ज्ञातुं वृत्ति शब्दस्य अत्र अर्थः अस्ति व्यवहारः। व्यवहारं
ज्ञातुम यम वनेचरम उक्तवान नियुक्तवान अयुक्त व्यवहारम ज्ञातुम। कीदृशीं वृत्तिं कीदृशं व्यवहारं तर्हि उच्यते पालनीम। पालनीम पाल्यते अनया इति पालनी। पाल धातोः अत्र ल्युट् प्रत्ययः वर्तते, अधिकरणे करणे वर्तते। पाल्यते अनया इति पालनी। पालिका इत्यर्थः, प्रतिष्ठापिका इत्यर्थः। तब पालनीं वृत्तिं ल्युट् प्रत्ययः अस्ति, ल्युट् प्रत्ययः टित् प्रत्ययः अस्ति, अतः पालन इति शब्दात् स्त्रियां टिड्ढान इति सूत्रेण ङीप् प्रत्ययः जातः वर्तते। पालनीं वृत्तिं, पालन संबंधिनीं वृत्तिं अथवा पालनीं पालनकर्त्रीं रक्षणकर्त्रीं वृत्तिं व्यवहारं ज्ञातुम। कस्य पालनीं वृत्तिं तर्हि उच्यते अधिपस्य। अधिप शब्दस्य अत्र अर्थः अस्ति राजा। अधिपः राजा, अधिकं पाति रक्षति इति अधिपः राजा। तो राज्ञः, अत्र अधिप शब्देन राजा दुर्योधनः गृह्यते। तो अधिपस्य दुर्योधनस्य पालनीं वृत्तिं वेदितुं यम अयुङ्क्त। अधिपस्य इत्यत्र षष्ठी अस्ति। सा षष्ठी वर्तते यत्र शेषे षष्ठी अस्ति। दुर्योधनस्य या वृत्तिः अस्ति पालनी वृत्तिः तां वेदितुं। कस्य अधिपस्य तर्हि उच्यते कुरूणाम् अधिपस्य। कुरुनामकाः कुरुसन्ततयः ये क्षत्रियाः आसन्, ते कुरवः उच्यन्ते। एवं कुरूणां निवासः यः भवति जनपदः, जनपदः स जनपदः अपि कुरुशब्देन उच्यते। कुरुशब्दात् अत्र अण् प्रत्ययः भवति, कुरु अण्। तर्हि कौरवाः इति भवेत्, किन्तु तथा नास्ति। जनपदे लुप् इति सूत्रं वर्तते, तस्मात् कुरुशब्दात् जनपदार्थे यः अण् प्रत्ययः तस्य लुक् जातः। तो कुरूणां निवासाः ये सन्ति जनपदाः, कुरुवंशजानां राज्ञां निवासभूताः ये प्रदेशाः सन्ति, निवासभूतानि यानि क्षेत्राणि सन्ति, तेषां राज्ञः दुर्योधनस्य वृत्तिं
कुरु प्रदेश शासकस्य दुर्योधनस्य इत्यर्थः भवति। तो कुरु निवास भूतानां जनपदानां अधिपस्य शासकस्य राज्ञः दुर्योधनस्य पालनीं वृत्तिं पुनः कस्य पालनीं तर्हि उच्यते श्रियः पालनीं। श्री शब्दस्य अर्थः अत्र लक्ष्मी भवति, राज्यलक्ष्मी भवति। तर्हि श्रियः पालनीं, लक्ष्म्याः पालनीं वृत्तिं, या वृत्तिः श्रियं पालयति, यया वृत्त्या श्रियः पाल्यन्ते, श्रीः पाल्यते, सा वर्तते पालनी वृत्तिः। तो श्रियः पालनी, अत्र श्रियः इति षष्ठी विभक्ति वर्तते। संबंधः अस्ति पालनी इति कृदंत शब्देन। पालनी इति कृदंत शब्दः अस्ति ल्युट् प्रत्ययान्तः, ल्युट् प्रत्ययः करणे वर्तते। तर्हि एकं सूत्रं पाणिनीयं वर्तते कर्तृकर्मणोः कृति कृदन्तेन योगे सति कर्तरि कर्मणि च षष्ठी भवति। कर्तृवाचकात् शब्दात् कर्मवाचकात् शब्दात् च षष्ठी भवति। अत्र श्रियः इति षष्ठी कर्मणि वर्तते। श्रीकर्मक पालनीं वृत्तिं। श्रियः इत्यत्र षष्ठी कस्मिन् अर्थे वर्तते? तर्हि कर्मणि वर्तते। श्री संबंधिनीं श्रीकर्मिकां पालनीं वृत्तिं। वृत्त्याः व्यवहारस्य विषयः कः? कुत्र व्यवहारः? तर्हि उच्यते प्रजासु। तब प्रजासु, प्रजा शब्दस्य अर्थः संततिः अपि भवति, जनः अपि भवति। अत्र प्रजा शब्देन जनाः ग्राह्याः, जनता ग्राह्या, जनसमूहः ग्राह्यः। तब प्रजासु जनेषु वृत्तिम्। अत्र प्रजासु इत्यत्र सप्तमी विभक्तिः विषये वर्तते। प्रजा विषया या वृत्तिः, यह व्यवहारः प्रजाभिः सह भवति, तं व्यवहारम्। तब प्रजा विषयां वृत्तिं वेदितुं यम अयुङ्क्त स वनेचरः युधिष्ठिरं समाययौ। एवं अन्वयः भवति युधिष्ठिरः कुरूणां कुरुजनपदानाम् अधिपस्य राज्ञः दुर्योधनस्य श्रियः लक्ष्म्याः पालनीं पालिकां प्रतिष्ठापिकां प्रजासु प्रजा विषयां वृत्तिं व्यवहारम्
वेदितुं ज्ञातुं यम अयुंक्त यम वनेचरम नियुक्तवान सह वर्णिलिंगी ब्रह्मचारी चिन्हधारी विदितः विज्ञानवान वृत्ति ज्ञानवान वनेचरः द्वैत वने समाययौ इति अर्थः भवति अस्य पद्यस्य। अत्र वंशस्थ छन्दः अस्ति। जतौ तु वंशस्थ मुदीरितं जरौ, यत्र जगणः तगणः जगणः रगणश्च एवं एकस्मिन् पादे द्वादश अक्षराणि भवन्ति, चत्वारः गणाः भवन्ति। अत्र श्री शब्दस्य पूर्वं प्रयोगः वर्तते। श्री शब्दः मंगलवाचकः वर्तते, अतः अत्र मंगलाचरणम् अपि विहितं वर्तते। एवं वस्तु निर्देशात्मकं मंगलम् इत्यपि वक्तुं शक्यते। छन्दः शास्त्रकाराः वदन्ति यत् आदौ जगणस्य प्रयोगः न कर्तव्यः, किन्तु अत्र श्रियः कु इति जगणस्य प्रयोगः कृतः। तर्हि तु दोषः वर्तते, अमंगलं स्यात्। तर्हि यत्र उच्यते यदि मंगलवाचकेन शब्देन घटितः भवति, रचितः भवति यदि गणः जगणः, तदा दोषः न भवति। गणदोष सत्वेपि श्री शब्दस्य मंगलवाचकत्वेन अत्र दोषः नास्ति। उक्तं वर्तते देवतावाचकाः शब्दाः ये च भद्रादिवाचकाः ते सर्वे नैव निन्द्यास्युः। लिपितः गणतोऽपि वा, गणतः दोषः तेषां न भवति। पालिनी शब्दस्य भावः जातः प्रतिष्ठापिका। प्रजाभिः सह तथा व्यवहारः कर्तव्यः, येन प्रजानां राजनि अनुरागः भवेत्। यदा प्रजानाम् अनुरागः राजनि भवति तदा श्रीः राज्ञः लक्ष्मीः प्रतिष्ठापिता भवति, प्रतिष्ठिता भवति। श्रियः याः भवन्ति, सम्पदः सन्ति, धनानि सन्ति, तानि प्रजारागमूलानि सन्ति। यस्मिन् राजनि प्रजानाम् अनुरागः भवति तत्रैव राजनि श्रियः सम्पदः प्रतिष्ठां प्राप्नुवन्ति। एवं अस्य पद्यस्य भावार्थः जातः। युधिष्ठिरः द्वैतवने निवसति स्म। तस्य जिज्ञासा जाता यत्
दुर्योधनः इदानीं राज्यं कथं पालयति, याः सम्पदः अस्माभिः अर्जिताः द्यूते तेन दुर्योधनेन शकुनिच्छलेन गृहीताः, ताः सम्पदः सम्यक् सन्ति अथवा न सन्ति, राज्यस्य कीदृशी व्यवस्था वर्तते, एतादृशाः अनेके विचाराः युधिष्ठिरस्य मनसि भवन्ति। तदा युधिष्ठिरः एकं वनेचरं वनजातीयः किरातः यः वर्तते तं कथयति, भवान् हस्तिनापुरं गच्छतु, तत्र दुर्योधनः कथं प्रजाः पालयति इति ज्ञात्वा अत्र आगच्छ। एवं युधिष्ठिरः यं वनेचरं नियुक्तवान्, स वनेचरः ब्रह्मचारिणः वेषं धृतवान्, गुप्तरूपेण तत्र दुर्योधनस्य राज्ये स्थितवान्। दुर्योधनस्य पालन संबंधिनीं वृत्तिं व्यवहारं ज्ञातवान्। तदनन्तरं पुनः श्रावयितुं द्वैतवने युधिष्ठिरस्य समीपे आगतवान्। एवं अस्य पद्यस्य अभिप्रायः वर्तते। अत्र अनेके प्रश्नाः भवितुम् अर्हन्ति। वर्णिलिङ्गी शब्दस्य कः अर्थः, वर्णि शब्दे कः प्रत्ययः, वर्णिलिङ्गी शब्दे कः समासः, विदितः अयं शब्दः कृदन्तः वर्तते अथवा तद्धित प्रत्ययान्तः, तो अच प्रत्ययान्तः अस्ति, अतः तद्धित प्रत्ययान्तः अस्ति। ज्ञानवान् इति अर्थः जातः। समाययौ इत्यत्र कः धातुः कः प्रत्ययः, पालिनीम् इत्यत्र कः धातुः कः प्रत्ययः, पालिनीम् इत्यत्र ल्युट् प्रत्ययः कस्मिन् अर्थे वर्तते, भावे अथवा करणे। कुरूणाम् इत्यस्य कः अर्थः, कुरूणां निवासाः इत्यर्थः जनपदाः। श्रियः इत्यस्य संबंधः केन सह वर्तते, तत्पालनीं। श्रियः अत्र षष्ठी कस्मिन् कारके वर्तते, कर्मणि। सूत्रं किं वर्तते, कर्तृकर्मणोः कृति इति। प्रजासु इत्यत्र सप्तमी विभक्तिः कस्मिन् अर्थे वर्तते, तर्हि विषये विषयत्वे प्रजा विषयां वृत्तिम् इत्यर्थः। वेदितुम् अत्र कः धातुः कः प्रत्ययः। द्वैतवने इत्यत्र द्वैत शब्दस्य कः अर्थः, वनेचरः इत्यत्र कः प्रत्ययः, वनेचरः इत्यत्र सप्तम्याः अलुक् कथं वर्तते, युधिष्ठिरम् इति यत्र सप्तम्याः अलुक् कथं वर्तते। युधि स्थिरः इति शब्दः वर्तते, तर्हि मूर्धन्यषकारः ष्टुत्वं च कथं जातम्, इत्यादयः अनेके प्रश्नाः भवितुम् अर्हन्ति। अस्मिन् पद्ये
किं कर्तृवाच्यं वर्तते अथवा कर्मवाच्यं वर्तते? तर्हि कर्तृवाच्यं वर्तते। कथं? यतः वनेचरः इति कर्ता अस्ति, तत्र प्रथमा अस्ति, तो उक्तः कर्ता यत्र भवति तत्र प्रथमा भवति वनेचरः समाययौ। कर्मवाच्यं कथं भविष्यति? तर्हि वनेचरः इत्यत्र तृतीया देया। वनेचरेण द्वैत वने युधिष्ठिरः समायये इति भविष्यति। तेन वर्णिलिंगिना विदितेन वनेचरेण युधिष्ठिरः समायये इति कर्मवाच्यं भविष्यति। एवं प्रथमः श्लोकः अस्ति, अस्य अयम् अभिप्रायः वर्तते इति भवद्भिः ज्ञातम्। अस्तु, एतावदेव।